ॐ नमो भगवते वासुदेवाय ॐ श्री कृष्ण परमात्मने नमः दशकम 39 योगमाया प्रादुर्भावम् कृष्ण जन्मोत्सवम् भवन्दमय भुत्वहन्द्य दुलोद्धो निस्सरन् ददर्श गगनोच्चलज्जलपराम् कलिन्दात्मजा अहो सलिलसञ्चयः स पुनरेन्द्रजालोदिदो जलौखैव तत्क्षणात् प्रपतमेयतामाययौ प्रसुप्तपशुपालिकाम् निभृतमारुदद् कवाडिकाम् पशुपवाडिकामाविशन् भवन्दमयमर्पयन् प्रसवतल्पके तत्पदाद् वहन् कपडकन्यकाम् स्वपुरमागतो वेगद तदस्त्वदनुजारवक्षपि भडोत्करनिवेदितप्रसववार्तयैवार्तिमान् विमुक्तचिकुरोत्करस्तुरितमापतन् भोजराड् अतुष्टैव दृष्टवान् भगिनिकाकरे कन्यकाम् ध्रुवम् कपडशालिनो मधुहरस्य माया भवेत् असा विदि किशोरिका भगिनिकाकरालिङ्गिता द्युपो नळिनिकान्दरादिव मृणाणिकामाक्षिपन् अयं त्वदनुजामजामुपलभट्टके पिष्टवान् ततो भवदुभासगो झडिरि मृत्युपाशादिव प्रभुच्यतरसैव सा समधिरूढरूपादरा अथ स्थलमजन्मुषि विकसतष्टबाहु स्फुरन् विहाय सा विनिष्पिष्टया

प्रलम्बभगपूतना प्रमुखदानवामानिन भवन्निधनकाम्यया च गदि कुमारकविमारका किमिव दुष्करं निष्कृपै ततः पशुपमन्दिरे मुकुन्द नन्दप्रिया प्रसूतिशयने शये रुवति किञ्चिदञ्जत्परे विभुध्य वनिता जनैस्तनय सम्भवे घोषिते मुदा किमु वदाम्यहो गोकुलम् खुलं। अहो घलु यशोदया नवकलाय चेतोहरं भवन्तमलमन्दिरे प्रथममापि वन्द्यादृशा पुनस्तनभरं निजं सपदि पाययन्द्या मनोहरतनुस्पृशा जगति पुण्यवन्दोजिता भवत्कुशलकाम्यया स खरुनन्दगोपस्तदा प्रभोदबरसङ्गुलोद्युचकुलाय किं नाददात् तथैव पशुपालका किमु न निरे जगत्त्रितयमङ्गल त्वमिह पाहि मा भवत्कुशलकाम्यया स खलु नन्दगोपस्तदा प्रबोदभरसङ्गुलोद्युजकुलाय किं नाददात् तथैव पशुपालका किमु न मङ्गलं निरे जगत्त्रितयमङ्गल त्वमिह पाहि हरे शरणं सर्वत्र गोविन्दनाम सङ्कीर्तनम् गोविन्दा गोविन्दा